वन्दे पद्मकराम् प्रसन्नवदनाम् सौभाग्यदाम् भाग्यदाम् भक्ताभ्याम् अभयप्रदाम् मणिगणैर्नानाविधैर्भूषिताम् भक्ताभीष्टफलप्रदाम् हरिहरब्रह्मादिभिः सेविताम् पार्श्वे पङ्कज शङ्खपद्मनिधिभिः युक्ताम् सदा शक्तिभिः सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोग्ने त्रिभुवनभूतिकरि प्रसीद मह्यम् ॐ प्रकृतिम् विकृतिम् विद्याम् सर्वभूतहितप्रदाम् श्रद्धाम् विभूतिम् सुरभिम् नमामि परमात्मिकाम् वाचम् पद्मालयाम् पद्माम् शुचिम् स्वाहा स्वधाम् सुधाम् धन्याम् हिरण्मयीम् लक्ष्मीम् नित्यपुष्टाम् विभावरीम् अरितिम् चरितिम् दीप्ताम् वसुधाम् वसुधारिणीम् नमामि कमलाम् कान्ताम् कामाक्षीम् क्रोधसम्भवाम् अनुग्रहपराम् बुद्धिम् अनदाम् हरिवल्लभाम् अशोकामममृताम् दीप्ताम् लोकशोकविनाशिनीम् नमामि धर्मनिलयाम् करुणाम् लोकमातरम् पद्मप्रियाम् पद्महस्ताम् पद्माक्षीम् पद्मसुन्दरीम् पद्मोद्भवाम् पद्ममुखीम् पद्मनाभप्रियां रमाम् पद्ममालादरा देवी पद्मिनी पद्मगन्धिनी चतुर्भुजाम् चन्द्ररूपाम् इन्दिरामिन्दुसीतलाम् आह्लादजननीम् तुष्टिम् शिवाम् शिवकरीम् सतीम् विमलाम् विश्वजननीम् तुष्टिम् दारिद्र्यनासिनीम् प्रीतिपुष्करिणीम् शान्ताम् शुक्लमाल्याम्बराम् श्रियम् भास्करीम् बिम्बनिलयाम् वरारोहाम् यशस्विनीम् वसुन्धरामुदाराङ्गाम् हरिणीम् हे ममारिणीम् धनधान्यकरीम् सिद्धिम् सैन्यसौम्याम् शुभप्रदाम् नृपवेश्म गतानन्दाम् वरलक्ष्मीम् वसुप्रदाम् शुभा हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीम् नवदुर्गाम् महाकालीम् ब्रह्म विष्णु शिवात्मिकाम् त्रिकालज्ञानसम्पन्नाम् नमामि भुवनेश्वरीम् लक्ष्मीम् क्षीरसमुद्रराजतनयाम् श्रीरङ्गदामेश्वरीम् दासीभूत समस्त लोकैकदीपाङ्कुराम् श्रीमन्मन्द कटाक्षलब्ध विभव ब्रह्मेन्द्र त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम् वन्दे मुकुन्दप्रियाम् मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोध जे कमल कोमल गर्भगौरी